अस्य श्री बगलामुखी स्तोत्रस्य नारद ऋषिः बगलामुखी देवता मम सन्निहितानां दुष्टानां विरोधीनां वाङ्मुखपद जिह्वाबुद्धीनां स्तम्भनार्थे श्री बगलामुखी वरप्रसाद सिद्ध्यर्थे जपे विनियोगाः। मध्ये सुदाब्धि मणिमण्डपरत्नविद्यां सिंहासनोपरि गतां परिपीतवर्णां पीताम्बराभरणमाल्य विभूषिताङ्गीं देवीं भजामि धृतमुद्गर वैरिजिह्वां जिह्वाग्रमादाय करेण देवी वामेन शत्रून् परिपीडयन्तीं गदाभिघातेन च दक्षिणेन पीताम्बराढ्यां द्विभुजां भजामि। चलत्कनककुण्डलोल्लसितचारुगण्डस्थलां लसत्कनकचम्पकद्युतिमदिन्दुबिम्बाननां गदाहतविपक्षकां कलितलोलजिह्वाचलां स्मरामि बगलामुखीं विमुखवाङ्मनस्तम्भिनीं पीयूषोदधिमध्यचारुविलसद्रक्तोत्पले मण्टपे सत्सिंहासनमौलिपतितरिपुं प्रेतासनाध्यासिनीं स्वर्णाभाङ्करपीडितारिरसनां भ्राम्यदगदां विभ्रमां यस्तवान्ध्यायति यन्ति तस्य विलयं सद्योऽथ सर्वापदाः देवी त्वच्चरणाम्बुजार्चनकृते यः पीतपुष्पाञ्जलिं भक्त्या वामकरे निधाय च मनुन्मन्त्री मनोज्ञाक्षरं पीठध्यानपरोऽथ कुम्भक वशाद्विजं स्मरेत् पार्थिवाः तस्यामित्रमुखस्य वाचि हृदये जाड्यं भवेत् तत्क्षणात् वादीमूकति कङ्कति क्षितिपतिर्वैश्वानरः शीतति क्रोधी शाम्यति दुर्जनः सुजनति क्षिप्रानुगः खञ्जति गर्वी खर्वति सर्वविच्च जडति त्वद्यन्त्रणायन्त्रिताः श्रीनित्ये बगलामुखी प्रतिदिनं कल्याणि तुभ्यं नमः। मन्त्रस्तावदयं विपक्षदलने स्तोत्रं पवित्रं च ते यन्त्रं वादिनियन्त्रणं त्रिजगतां जैत्रं च चित्रं च ते मातः श्रीबगलेति नाम ललितं यस्यास्ति जन्तोर्मुखे त्वन्नामग्रहणेन संसदि मुखस्तम्भो भवेद्वादिनां दुष्टस्तम्भनमुग्रविघ्नशमनं दारिद्र्यविद्रावणं बुभृद्भीषमनं चलन् मृगदृशां चेतः समाकर्षणं सौभाग्येकनिकेतनं समदृश कारुण्यपूर्णामृतं मृत्योर्मारणमाविरस्तु पुरतो मातस्त्वदीयं वपुः मातर्भञ्जय मे विपक्षवदनां जिह्वां च सङ्कीलय ब्राह्मीं मुद्रय नाशयाशुधिषणां मुग्रां गतिं स्तम्भय शत्रुंश्चूर्णय देवि तीक्ष्णगदया गौराङ्गी पीताम्बरे
विघ्नौघं बगले हर प्रणमतां कारुण्यपूर्णे क्षणे मातर्भैरवि भद्रकाली विजये वाराही विश्वाश्रये श्रीविद्ये समये महेशि बगले कामेशि रामे रमे मातङ्गी त्रिपुरे परात्परतरे स्वर्गापवर्गप्रदे दासोऽहं शरणागतः करुणया विश्वेश्वरी त्राहि माम् संरम्भे सौरसङ्घे प्रहरणसमये बन्धने वारिमध्ये विद्यावादे विवादे प्रतिकृति नृपतौ दिव्यकाले निशायाम् वश्ये वा स्तम्भने वा रिपुवधसमये निर्जने वा वने वा गच्छस्तिष्ठं श्रीकालं यदि पठति शिवं प्राप्नुयादाशु धीराः त्वं विद्या परमात्रिलोकजननी विघ्नौघसञ्छेदिनी योषाकर्षणकारिणी त्रिजगतामानन्दसंवर्धिनी दुष्टोच्चाटनकारिणी जनमन सम्मोहसन्दायिनी जिह्वाकीलन भैरवी विजयते ब्रह्मास्त्रमन्त्रो यथा विद्याः लक्ष्मीः सर्वसौभाग्यमायुः पुत्रैः पौत्रैः सर्वसाम्राज्यसिद्धिः मानं भोगो वश्यमारोग्यसौख्यं प्राप्तं तत्तद्भुतलेऽस्मिन्नरेण यकृतं जपसन्नाहं गदितं परमेश्वरी दुष्टानां निग्रहार्थाय तद्गृहाण नमोऽस्तु ते ब्रह्मास्त्रमिति विख्यातं त्रिषु लोकेषु विश्रुतं गुरुभक्ताय दातव्यं न देयं यस्य कस्यचित् पीताम्बरां च द्विभुजां त्रिनेत्रां गात्रकोमलां शिलामुद्गरहस्तां च स्मरेत्तां बगलामुखीम् नित्यं स्तोत्रमिदं पवित्रमहियो देव्याः पठत्यादरात् धृत्वा यन्त्रमिदं तथैव समरे बाहौ करे वागले राजानोऽप्यरयो मदान्धकरिण सर्पाः मृगेन्द्रदिकाः ते वै यन्ति विमोहिता रिपुगणाः लक्ष्मीः स्थिरा सिद्धयः इति श्रीरुद्रयामले तन्त्रे श्रीबगलामुखी स्तोत्रम्।